दयागर सभापते तव तु बिल्वपत्रादिभिः समर्च्य पद पंगजम् सुलभमेव कैवल्यदम् कदाहमभवम् धियो विषयलम्पटोज्ञः कथम् चिदंबर महानटम् हृदि विचिन्तये संततम् न चास्मि कुशल स्मृतौ स्मृतिपुराण काव्येषु वा कलासु विविधासु वा परिचितोऽस्म्यहम् नैव भोः कथम् नु मयि भूभुजाम् भवतु हर्षपूरस्वतः चिदंबर महानटम् हृदि विचिन्तये त्वामहम् नटेश सुरपूजितम् तव तु कुञ्चिदाङ्घ्रिम् जनाः विचिन्त्य सकलेप्सितम् समुपयन्ति भक्ता न किम् कथम् नु विषयोन्मुखः शिवकपर्दिनम् सन्ततम् चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् सदाशिव भवाम् स्मृतः क्षणिकतोऽपि सर्वार्तिः विना समयदेशकालः भाग्यहीनस्त्वयम् त्वदीय परिचिन्तन रहित नष्टजन्मा सदा चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् त्वमेव जनको मम त्वमसि मे प्रसूरुन्मनाः त्वमेव सुहृदुत्तमः त्वमसि सूनुरादादयः भवन्तमगजाधिप त्रिदश सार्वभौमत्वकम् चिदम्बर महानटम् हृदि विचिन्तये सन्ततम् मृकण्डुतनयम् पुरा शमनपाश सम्पीडितम् यदीय पदपङ्कजम् शरणमेवावापस्वकम् निहत्य यमुनाग्रजम् शिततमत्रिशूलेन तम् चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् उमासखचिदात्मकम् कवतु दिव्यरूपम् विभो हृदन्तर निविष्टम् अहमपारयन् वीक्षितुम् उधैव विचरन् बहिर्व्यपनयम् सकालम् कदा चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् विमृश्य मयि किल्बिषान् अवधुनोत्ययम् नार्हति प्रकाममतिदुष्टधीः मम पदाब्जयोः संसृजम् इति क्षिपसि चेत् प्रभो कमुपयामि भीतस्त्वतः चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् जनाः कति कति त्रिगो सकल वेद सारात्मकम् पुरातन जनः कृते सुकृत वञ्चयैः स्वाम् किल समर्च कृतिनो न किम् दुरितकृत् कथम् त्वामहम् चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् पतञ्जलि तपः फलम् मुनिजनौघ जीवातुकम् प्रपन्न जनकल्पकम् विधिहृदब्ज संवासिनम् सुपूजितमहर्निशम् श्रुतिपथैक निष्ठैर्द्विजैः चिदम्बर महानटम् हृदि विचिन्तये त्वामकम् डमरुक मृगरोचेष्केशरोचिष्णुपाणिः दरहसित विरजन् मञ्जुळास्याम्बुजश्रीः दयाकर सभापते तव तु बिल्वपत्रादिभिः समर्च्य पद पङ्कजम् सुलभमेव कैवल्यदम् कदाहमभवम् धियो विषयलम्पटोज्ञः कथम् चिदम्बर महानटम् हृदि विचिन्तये सन्ततम् न चास्मि कुशल स्मृतौ स्मृतिपुराण काव्येषु वा कलासु विविधासु वा परिचितोऽस्म्यहम् नैव भोः कथम् नु मयि भूभुजाम् भवतु हर्षपूरस्वतः।